ऋं रुद्राय नमः। पूर्वे श्वेताम्बरं देवम् आग्नेयां रुद्रभैरवम् दक्षिणे चण्डरूपाय नैऋत्यां क्रोधभैरवम् पश्चिमे उन्नतग्रीवं वायव्यां कालभैरवम् उत्तरे सिद्धिसिद्धान्तम् ईशान्यां शिवकरपुरम् ऊर्ध्वं कालविरूपाय अम्बरे मल्लहारिणीम् अन्तरिक्षं सदानन्दं जलकोटिस्वरूपनम् एवम् एकादशं देवं रक्षे त्रैलोक्य सर्वदा विजये सर्वकामार्थं क्षेत्रपालमहीतले भूर्वमध्ये तु ओंकारं द्विदले सहस्रभावनः नेत्रे त्रिपुरान्तकं देवं नासिके कामहारकं मुखे मुमुक्षनाथं च कंठं कर्मकलामृतं हृदयं हरिलिंगाय स्कन्धे कर्म हरिप्रियं पृष्ठे प्रलयरुद्राय उदरे उदरार्जकं मध्ये रक्षतु कार्यार्थं नाभिं नारदजायते गुह्यं गुरुनाफान जङ्घे जीवप्रबोद्धकं जानुमण्डलनाथाय पदप्रासादप्राप्तये अङ्गुष्ठे सर्वतीर्थानि सर्वाङ्गे परमेश्वरः एवं अङ्गेषु दिव्यस्य मार्तण्डं स्वरूपिणं प्रथमं काशीनाथाय द्वितीये पञ्चलिङ्गयो तृतीयं प्रेमलिङ्गाय चतुर्थे देवरूपिणं पञ्चमं पञ्चप्राणाय षड्भुजं क्षेमदायकं सप्तकं सपाकं सिद्धिम् अष्टमं अम्बिकाप्रियं नवमं नागदं च दशमं शोषहारकम् एकादशं महारुद्रं द्वादशं ज्योतिर्लिङ्गयोः त्रयोदशं त्रयोयोगिञ्च चतुर्दशं भुवनत्रये पञ्चदशं मण्डलं पूर्वं षोडशं च समाधिने सप्तदशं गुह्यरूपम् अष्टादश च अम्बजं नवदशं नैसर्गिकं देवं तन्नो देवी प्रसन्नता एकोनविंशतिनामानि विश्वम्भरस्वरूपयो ज्ञानसिद्धि भवेत् प्राप्ति एकादशं जपं जले श्मशाने दशपाठं च सप्तवारं पठेन्नरः सर्वां भवेद्धरि संग्रामे विजये भवेत् अश्वत्थं बिल्वं मन्दारं चन्दनं धातुपञ्चकं श्यामा सुगन्धिं कदम्बा नववारं पठेत् सुखं मन्त्रसिद्धिं नवरात्रेण अष्टरात्रं च दैवतं पञ्चरात्रे जनवश्यं त्रिरात्रं त्रिसमाहितः द्विरात्रं व्याघ्रसर्पाणां मोहनं मन्त्रमालिका एवं हृदयं मार्तण्डं पठं शुभफलं जपेत् मार्तण्डं क्षेत्रमान्यो वा कर्मधर्मासुखो वहम् एवं विंशतिते कार्यं मार्तण्डं रूपदर्शनं भावार्थं तारको देवो परब्रह्मस्वरूपनं परब्रह्मस्वरूपिणम् ॐ नमः। ऋं रुद्राय नमः। पूर्वे श्वेताम्बरं देवम् आग्नेयां रुद्रभैरवम् दक्षिणे चण्डरूपाय नैऋत्यां क्रोधभैरवम् पश्चिमे उन्नतग्रीवं वायव्यां कालभैरवम् उत्तरे सिद्धिसिद्धान्तम् ईशान्यां शिवकरपुरम् ऊर्ध्वं कालविरूपाय अम्बरे मल्लहारिणीम् अन्तरिक्षं सदानन्दं जलकोटिस्वरूपनम् एवम् एकादशं देवं रक्षे त्रैलोक्य सर्वदा विजये सर्वकामार्थं क्षेत्रपालमहीतले
भूर्वमध्ये तु ओङ्कारं द्विदले सहस्रभावनः नेत्रे त्रिपुरान्तकं देवं नासिके कामहारकं मुखे मुमुक्षनाथं च कण्ठं कर्मकलामृतं हृदयं हरिलिङ्गाय स्कन्धे कर्म हरिप्रियं पृष्ठे प्रलयरुद्राय उदरे उदरार्जकं मध्ये रक्षतु कार्यार्थं नाभिं नारदजायते गुह्यं गुरुनाफान जङ्घे जीवप्रबोद्धुकं जानुमण्डलनाथाय पदप्रासादप्राप्तये अङ्गुष्ठे सर्वतीर्थानि सर्वाङ्गे परमेश्वरः एवं अङ्गेषु दिव्यस्य मार्तण्डं स्वरूपिणं प्रथमं काशीनाथाय द्वितीये पञ्चलिङ्गयो तृतीयं प्रेमलिङ्गाय चतुर्थे देवरूपिणं पञ्चमं पञ्चप्राणाय षड्भुजं क्षेमदायकं सप्तकं सपाकं सिद्धिम् अष्टमम् अम्बिकाप्रियं नवमं नागदं च दशमं शोषहारकम् एकादशं महारुद्रं द्वादशं ज्योतिलिङ्गयोः त्रयोदशं त्रयोयोगिञ्च चतुर्दशं भुवनत्रये पञ्चदशं मण्डलं पूर्वं षोडशं च समाधिने सप्तदशं गुह्यरूपम् अष्टादश च अम्बजं नवदशं नैसर्गिकं देवं तन्नो देवी प्रसन्नता एकोनविंशतिनामानि विश्वम्भरस्वरूपयो ज्ञानसिद्धि भवेत्प्राप्ति एकादशं जपं जले श्मशाने दशपाठं च सप्तवारं पठेन्नरः सर्वां भवेद्धरि संग्रामे विजये भवेत् अश्वत्थं बिल्वं मन्दारं चन्दनं धातुपञ्चकं श्यामा सुगन्धिं कदम्बा नववारं पठेत् सुखं मन्त्रसिद्धिं नवरात्रेण अष्टरात्रं च दैवतं पञ्चरात्रे जनवश्यं त्रिरात्रं त्रिसमाहितः द्विरात्रं व्याघ्रसर्पाणां मोहनं मन्त्रमालिका एवं हृदयं मार्तण्डं पठं शुभफलं जपेत् मार्तण्डं क्षेत्रमान्यो वा कर्मधर्मासुखो वहम् एवं विंशतिते कार्यं मार्तण्डं रूपदर्शनं भावार्थं तारको देवो परब्रह्मस्वरूपनं परब्रह्मस्वरूपिणम् ॐ नमः इति ॐ रुद्राय नमः पूर्वे श्वेताम्बरं देवम् आग्नेयां रुद्रभैरवं दक्षिणे चण्डरूपाय नैऋत्यां क्रोधभैरवं पश्चिमे उन्नतग्रीवं वायव्यां कालभैरवम् उत्तरे सिद्धिसिद्धान्तम् ईशान्यां शिवकर्पूरम् ऊर्ध्वं कालविरूपाय अम्बरे मल्लहारिणीम् अन्तरिक्षं सदानन्दं जलकोटिस्वरूपणम् एवम् एकादशं देवं रक्षे त्रैलोक्य सर्वदा विजये सर्वकामार्थं क्षेत्रपालमहीतले भूर्वमध्ये तु ओङ्कारं द्विदले सहस्रभावनः नेत्रे त्रिपुरान्तकं देवं नासिके कामहारकं मुखे मुमुक्षनाथं च कण्ठं कर्मकलामृतं हृदयं हरिलिङ्गाय स्कन्धे कर्म हरिप्रियं पृष्ठे प्रलयरुद्राय उदरे उदरार्जकं मध्ये रक्षतु कार्यार्थं नाभिं नारदजायते गुह्यं गुरुनाफान जङ्घे जीवप्रबोद्धुकं जानुमण्डलनाथाय पदप्रासादप्राप्तये अङ्गुष्ठे सर्वतीर्थानि सर्वाङ्गे परमेश्वरः एवम् अङ्गेषु दिव्यस्य
मार्तण्डं स्वरूपिणं प्रथमं काशीनाथाय द्वितीये पञ्चलिङ्गयो तृतीयं प्रेमलिङ्गाय चतुर्थे देवरूपिणं पञ्चमं पञ्चप्राणाय षड्भुजं क्षेमदायकं सप्तकं सपाकं सिद्धिम् अष्टमम् अम्बिकाप्रियं नवमं नागदं च दशमं शोषहारकम् एकादशं महारुद्रं द्वादशं ज्योतिर्लिङ्गयोः त्रयोदशं त्रयोयोगिञ्च चतुर्दशं भुवनत्रये पञ्चदशं मण्डलं पूर्वं षोडशं च समाधिने सप्तदशं गुह्यरूपम् अष्टादश च अम्बजं नवदशं नैसर्गिकं देवं तन्नो देवी प्रसन्नता एकोनविंशतिनामानि विश्वम्भरस्वरूपयो ज्ञानसिद्धि भवेत् प्राप्ति एकादशं जपं जले श्मशाने दशपाठं च सप्तवारं पठेन्नरः सर्वां भवेद् हरि सङ्ग्रामे विजये भवेत् अश्वत्थं बिल्वं मन्दारं चन्दनं धातुपञ्चकं श्यामा सुगन्धिं कदम्बा नववारं पठेत् सुखं मन्त्रसिद्धिं नवरात्रेण अष्टरात्रं च दैवतं पञ्चरात्रे जनवश्यं त्रिरात्रं त्रिसमाहितः द्विरात्रं व्याघ्रसर्पाणां मोहनं मन्त्रमालिका एवं हृदयं मार्तण्डं पठं शुभफलं जपेत् मार्तण्डं क्षेत्रमान्यो वा कर्मधर्मा सुखोऽवहम् एवं विंशतिते कार्यं मार्तण्डं रूपदर्शनं भावार्थं तारको देवो परब्रह्मस्वरूपनं परब्रह्मस्वरूपिणम् ॐ नमहिते ऋं रुद्राय नमः पूर्वे श्वेताम्बरं देवम् आग्नेयां रुद्रभैरवं दक्षिणे चण्डरूपाय नैऋत्यां क्रोधभैरवं पश्चिमे उन्नतग्रीवं वायव्यां कालभैरवम् उत्तरे सिद्धिसिद्धान्तम् ईशान्यां शिवकर्पूरम् ऊर्ध्वं कालविरूपाय अम्बरे मल्लहारिणीम् अन्तरिक्षं सदानन्दं जलकोटिस्वरूपणम् एवम् एकादशं देवं रक्षे त्रैलोक्य सर्वदा विजये सर्वकामार्थं क्षेत्रपालमहीतले भूर्वमध्ये तु ओङ्कारं द्विदले सहस्रभावनः नेत्रे त्रिपुरान्तकं देवं नासिके कामहारकं मुखे मुमुक्षनाथं च कण्ठं कर्मकलामृतं हृदयं हरिलिङ्गाय स्कन्धे कर्म हरिप्रियं पृष्ठे प्रलयरुद्राय उदरे उदरार्जकं मध्ये रक्षतु कार्यार्थं नाभिं नारद जायते गुह्यं गुरुनाफान जङ्घे जीवप्रबोद्धुकं जानुमण्डलनाथाय पदप्रासादप्राप्तये अङ्गुष्ठे सर्वतीर्थानि सर्वाङ्गे परमेश्वरः एवं अङ्गेषु दिव्यस्य मार्तण्डं स्वरूपिणं प्रथमं काशीनाथाय द्वितीये पञ्चलिङ्गयो तृतीयं प्रेमलिङ्गाय चतुर्थे देवरूपिणं पञ्चमं पञ्चप्राणाय षड्भुजं क्षेमदायकं सप्तकं सपाकं सिद्धिम् अष्टमम् अम्बिकाप्रियं नवमं नागदं च दशमं शोषहारकम् एकादशं महारुद्रं द्वादशं ज्योतिर्लिङ्गयोः त्रयोदशं त्रयोयोगिञ्च चतुर्दशं भुवनत्रये पञ्चदशं मण्डलं पूर्वं षोडशं च समाधिने सप्तदशं गुह्यरूपम् अष्टादश च अम्बजं नवदशं नैसर्गिकं देवं
तन्नो देवी प्रसन्नता। एकोनविंशतिनामानि विश्वम्भरस्वरूपयो ज्ञानसिद्धि भवेत् प्राप्ति एकादशं जपं जले। श्मशाने दशपाठं च सप्तवारं पठेन्नरः सर्वां भवेद् हरि संग्रामे विजये भवेत्। अश्वत्थं बिल्वं मन्दारं चन्दनं धातु पञ्चकं श्यामा सुगन्धिं कदम्बा नववारं पठेत् सुखं। मन्त्रसिद्धिं नवरात्रेण अष्टरात्रं च दैवतं पञ्चरात्रे जनवश्यं त्रिरात्रं त्रिसमाहितः। द्विरात्रं व्याघ्रसर्पाणां मोहनं मन्त्रमालिका। एवं हृदयं मार्तण्डं पठं शुभफलं जपेत्। मार्तण्डं क्षेत्रमान्यो वा कर्मधर्मा सुखोऽवहम्। एवं विंशतिते कार्यं मार्तण्डं रूपदर्शनं। भावार्थं तारको देवो परब्रह्मस्वरूपनं परब्रह्मस्वरूपिणम् ॐ नमः इति। ऋं रुद्राय नमः। पूर्वे श्वेताम्बरं देवम् आग्नेयां रुद्रभैरवं दक्षिणे चण्डरूपाय नैऋत्यां क्रोधभैरवं पश्चिमे उन्नतग्रीवं वायव्यां कालभैरवम् उत्तरे सिद्धिसिद्धान्तं ईशान्यां शिवकर्पूरम् ऊर्ध्वं कालविरूपाय अम्बरे मल्लहारिणीम् अन्तरिक्षं सदानन्दं जलकोटिस्वरूपनम्। एवम् एकादशं देवं रक्षे त्रैलोक्य सर्वदा विजये सर्वकामार्थं क्षेत्रपालमहीतले। भूर्वमध्ये तु ओङ्कारं द्विदले सहस्रभावनः नेत्रे त्रिपुरान्तकं देवं नासिके कामहारकं मुखे मुमुक्षनाथं च कण्ठं कर्मकलामृतं हृदयं हरिलिङ्गाय स्कन्धे कर्म हरिप्रियं पृष्ठे प्रलयरुद्राय उदरे उदरार्जकं मध्ये रक्षतु कार्यार्थं नाभिं नारद जायते गुह्यं गुरुनाफान जङ्घे जीवप्रबोद्धुकं जानुमण्डलनाथाय पदप्रासादप्राप्तये अङ्गुष्ठे सर्वतीर्थानि सर्वाङ्गे परमेश्वरः एवं अङ्गेषु दिव्यस्य मार्तण्डं स्वरूपिणं प्रथमं काशीनाथाय द्वितीये पञ्चलिङ्गयो तृतीयं प्रेमलिङ्गाय चतुर्थे देवरूपिणं पञ्चमं पञ्चप्राणाय षड्भुजं क्षेमदायकं सप्तकं सपाकं सिद्धिम् अष्टमम् अम्बिकाप्रियं नवमं नागदं च दशमं शोषहारकम् एकादशं महारुद्रं द्वादशं ज्योतिर्लिङ्गयोः त्रयोदशं त्रयोयोगिञ्च चतुर्दशं भुवनत्रये पञ्चदशं मण्डलं पूर्वं षोडशं च समाधिने सप्तदशं गुह्यरूपम् अष्टादश च अम्बजं नवदशं नैसर्गिकं देवं तन्नो देवी प्रसन्नता। एकोनविंशतिनामानि विश्वम्भरस्वरूपयो ज्ञानसिद्धि भवेत् प्राप्ति एकादशं जपं जले। श्मशाने दशपाठं च सप्तवारं पठेन्नरः सर्वां भवेद् हरि संग्रामे विजये भवेत्। अश्वत्थं बिल्वं मन्दारं चन्दनं धातु पञ्चकं श्यामा सुगन्धिं कदम्बा नववारं पठेत् सुखं। मन्त्रसिद्धिं नवरात्रेण अष्टरात्रं च दैवतं पञ्चरात्रे जनवश्यं त्रिरात्रं त्रिसमाहितः। द्विरात्रं व्याघ्रसर्पाणां मोहनं मन्त्रमालिका। एवं हृदयं मार्तण्डं पठं शुभफलं जपेत्।
मार्तण्डं क्षेत्रमान्यो वा कर्मधर्मासुखोऽवहम् एवं विंशतिते कार्यं मार्तण्डं रूपदर्शनं भावार्थं तारको देवो परब्रह्मस्वरूपिणम् ॐ नमः इति। ॐ रुद्राय नमः। पूर्वे श्वेताम्बरं देवम् आग्नेयां रुद्रभैरवं दक्षिणे चण्डरूपाय नैऋत्यां क्रोधभैरवं पश्चिमे उन्नतग्रीवं वायव्यां कालभैरवम् उत्तरे सिद्धिसिद्धान्तम् ईशान्यां शिवकर्पूरम् ऊर्ध्वं कालविरूपाय अम्बरे मल्लहारिणीम् अन्तरिक्षं सदानन्दं जलकोटिस्वरूपनम् एवम् एकादशं देवं रक्षे त्रैलोक्य सर्वदा विजये सर्वकामार्थं क्षेत्रपालमहीतले भूर्वमध्ये तु ओङ्कारं द्विदले सहस्रभावनः नेत्रे त्रिपुरान्तकं देवं नासिके कामहारकं मुखे मुमुक्षनाथं च कण्ठं कर्मकलामृतं हृदयं हरिलिङ्गाय स्कन्धे कर्म हरिप्रियं पृष्ठे प्रलयरुद्राय उदरे उदरार्जकं मध्ये रक्षतु कार्यार्थं नाभिं नारदजायते गुह्यं गुरुनाफान जङ्घे जीवप्रबोद्धुकं जानुमण्डलनाथाय पदप्रासादप्राप्तये अङ्गुष्ठे सर्वतीर्थानि सर्वाङ्गे परमेश्वरः एवं अङ्गेषु दिव्यस्य मार्तण्डं स्वरूपिणं प्रथमं काशीनाथाय द्वितीये पञ्चलिङ्गयो तृतीयं प्रेमलिङ्गाय चतुर्थे देवरूपिणं पञ्चमं पञ्चप्राणाय षड्भुजं क्षेमदायकं सप्तकं सपाकं सिद्धिम् अष्टमम् अम्बिकाप्रियं नवमं नागदं च दशमं शोषहारकम् एकादशं महारुद्रं द्वादशं ज्योतिलिङ्गयोः त्रयोदशं त्रयोयोगिञ्च चतुर्दशं भुवनत्रये पञ्चदशं मण्डलं पूर्वं षोडशं च समाधिने सप्तदशं गुह्यरूपम् अष्टादशजम्बजं नवदशं नैसर्गिकं देवं तन्नो देवी प्रसन्नदा एकोनविंशतिनामानि विश्वम्भरस्वरूपयो ज्ञानसिद्धि भवेत्प्राप्ति एकादशं जपं जले श्मशाने दशपाठं च सप्तवारं पठेन्नरः सर्वां भवेद्धरि सङ्ग्रामे विजये भवेत् अश्वत्थं बिल्वं मन्दारं चन्दनं धातुपञ्चकं श्यामा सुगन्धिं कदम्बा नववारं पठेत् सुखं मन्त्रसिद्धिं नवरात्रेण अष्टरात्रं च दैवतं पञ्चरात्रे जनवश्यं त्रिरात्रं त्रिसमाहितः द्विरात्रं व्याघ्रसर्पाणां मोहनं मन्त्रमालिका एवं हृदयं मार्तण्डं पठं शुभफलं जपेत् मार्तण्डं क्षेत्रमान्यो वा कर्मधर्मासुखोऽवहम् एवं विंशतिते कार्यं मार्तण्डं रूपदर्शनं भावार्थं तारको देवो परब्रह्मस्वरूपिणम् ॐ नमः इति। ॐ रुद्राय नमः। पूर्वे श्वेताम्बरं देवम् आग्नेयां रुद्रभैरवं दक्षिणे चण्डरूपाय नैऋत्यां क्रोधभैरवं पश्चिमे उन्नतग्रीवं वायव्यां कालभैरवम् उत्तरे सिद्धिसिद्धान्तम् ईशान्यां शिवकर्पूरम् ऊर्ध्वं कालविरूपाय
अम्बरे मल्लहारिणीम् अन्तरिक्षं सदानन्दं जलकोटिस्वरूपनम् एवम् एकादशं देवं रक्षे त्रैलोक्य सर्वदा विजये सर्वकामार्थं क्षेत्रपालमहीतले भूर्वमध्ये तु ओङ्कारं द्विदले सहस्रभावनः नेत्रे त्रिपुरान्तकं देवं नासिके कामहारकं मुखे मुमुक्षनाथं च कण्ठं कर्मकलामृतं हृदयं हरिलिङ्गाय स्कन्धे कर्म हरिप्रियं पृष्ठे प्रलयरुद्राय उदरे उदरार्जकं मध्ये रक्षतु कार्यार्थं नाभिं नारद जायते गुह्यं गुरुनाफान जङ्घे जीवप्रबोद्धुकं जानुमण्डलनाथाय पदप्रासादप्राप्तये अङ्गुष्ठे सर्वतीर्थानि सर्वाङ्गे परमेश्वरः एवं अङ्गेषु दिव्यस्य मार्तण्डं स्वरूपिणं प्रथमं काशीनाथाय द्वितीये पञ्चलिङ्गयो तृतीयं प्रेमलिङ्गाय चतुर्थे देवरूपिणं पञ्चमं पञ्चप्राणाय षड्भुजं क्षेमदायकं सप्तकं सपाकं सिद्धिम् अष्टमम् अम्बिकाप्रियं नवमं नागदं च दशमं शोषहारकम् एकादशं महारुद्रं द्वादशं ज्योतिर्लिङ्गयोः त्रयोदशं त्रयोयोगिञ्च चतुर्दशं भुवनत्रये पञ्चदशं मण्डलं पूर्वं षोडशं च समाधिने सप्तदशं गुह्यरूपम् अष्टादश च अम्बजं नवदशं नैसर्गिकं देवं तन्नो देवी प्रसन्नता एकोनविंशतिनामानि विश्वम्भरस्वरूपयो ज्ञानसिद्धि भवेत् प्राप्ति एकादशं जपं जले श्मशाने दशपाठं च सप्तवारं पठेन्नरः सर्वां भवेद् हरि सङ्ग्रामे विजये भवेत् अश्वत्थं बिल्वं मन्दारं चन्दनं धातुपञ्चकं श्यामा सुगन्धिं कदम्बा नववारं पठेत् सुखं मन्त्रसिद्धिं नवरात्रेण अष्टरात्रं च दैवतं पञ्चरात्रे जनवश्यं त्रिरात्रं त्रिसमाहितः द्विरात्रं व्याघ्रसर्पाणां मोहनं मन्त्रमालिका एवं हृदयं मार्तण्डं पठं शुभफलं जपेत् मार्तण्डं क्षेत्रमान्यो वा कर्मधर्मा सुखोऽवहम् एवं विंशतिते कार्यं मार्तण्डं रूपदर्शनं भावार्थं तारको देवो परब्रह्मस्वरूपनं परब्रह्मस्वरूपिणम् ॐ नमः इति।